ॐ नमः शिवाय। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्दास्तु ममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं कैलासाद्रिनिभं शशाङ्ककलया स्फूर्जज्जडामण्डलं नासालोकनतत्परं त्रिनयनं वीरासनाध्यासितं मुद्राटङ्गकुरङ्गजानुविलसद्बाहुं प्रसन्नाननं कक्षाबद्धभुजङ्गमं मुनिवृतं वन्दे महेशं परम्। नमः पराय देवाय शङ्कराय महात्मने कामिने नीलकण्ठाय निर्मलाय कपर्दिने निर्विकल्पाय शान्ताय निरहङ्कारिणे नमः। अनर्घाय विशालाय सालहस्ताय ते नमः। निरञ्जनाय शर्वाय श्रुताय च परात्मने नमः शिवाय भर्गाय गुणातीताय वेधसे। महादेवाय पीताय पार्वतीपतये नमः। केवलाय महेशाय विशुद्धाय बुधात्मने कैवल्याय सुदेशाय निःस्पृहाय स्वरूपिणे नमः सोमविभूषाय कालायामिततेजसे अजराय जगत्पित्रे जनकाय पिनाकिने निराधाराय सिंहाय मायातीताय ते नमः। बीजाय सर्पभूषाय पशूनां पतये नमः। पुरन्दराय भद्राय पुरुषाय महीयसे महासन्तोषरूपाय ज्ञानिने शुद्धबुद्धये नमो वृद्धस्वरूपाय तपसे परमात्मने पूर्वजाय सुरेशाय ब्रह्मणे नन्दमूर्तये निरक्षराय सूक्ष्माय कैलासपतये नमः। निरामयाय कान्दाय निरातङ्गाय ते नमः। निरालम्बाय विश्वाय नित्याय यतये नमः। आत्मारामाय भव्याय पूज्याय परमेष्ठिने विकर्तनाय सूर्याय शम्भवे विश्वरूपिणे ताराय हंसनाथाय प्रतिसर्याय ते नमः। परावरेशरुद्राय भवायालङ्घ्यशक्तये इन्द्रध्वंसनिधीशाय कालहन्द्रे मनस्विने विश्वमात्रे जगद्धात्रे जगन्नेत्रे नमो नमः। जटिलाय विरागाय पवित्राय मृढाय च निरवद्याय पात्राय स्तेनानां पतये नमः। नादाय रविनेत्राय व्योमकेशाय ते नमः। चतुर्भोगाय साराय योगिने नन्दगामिने धर्मिष्ठाय वरिष्ठाय पुरत्रयविघातिने गरिष्ठाय गिरीशाय वरदाय नमो नमः। व्याघ्रचर्माम्बरायाध दिशावस्त्राय ते नमः। परमप्रेममन्द्राय प्रथमाय सुचक्षुषे आद्याय शूलहस्ताय शितिकण्ठाय ते नमः। उग्राय वामदेवाय श्रीकण्ठाय नमो नमः। विश्वेश्वराय सूर्याय गौरीशाय वराय च मृत्युञ्जयाय वीराय वीरभद्राय ते नमः। कामनाशाय गुरवे मुक्तिनाथाय ते नमः। विरूपाक्षाय सूताय मन्निनेत्राय ते नमः। जलन्धरशिरश्छेत्रे हविषेहितकारिणे महाकालाय वैद्याय सङ्घृणेशाय ते नमः। नमः ओंकाररूपाय सोमनाथाय ते नमः। रामेश्वराय शुचये भौमेशाय नमो नमः। त्र्यम्बकाय निरीहाय केदाराय नमो नमः। गङ्गाधराय कवये नागनाथाय ते नमः। भस्मप्रियाय सूर्याय लक्ष्मीशाय नमो नमः। पूर्णाय भूतपतये सर्वज्ञाय दयालवे धर्माय धनदेशाय गजचर्माम्बराय च फालनेत्राय यज्ञाय श्रीशैलपतये नमः। कृशानुरेतसे नीललोहिताय नमो नमः। अन्धकासुरहन्द्रे च पावनाय बलाय च चैतन्याय त्रिनेत्राय दक्षनाशकराय च नमः। सहस्रशिरसे जयरूपाय ते नमः। सहस्रचरणायाध योगिहृत्पद्मवासिने सद्योजाताय वन्द्याय सर्वदेवमयाय च आमोदाय प्रगल्भाय गायत्रीवल्लभाय च व्योमाकाराय विप्राय नमो विप्रप्रियाय च अघोराय सुवेशाय श्वेतरूपाय ते नमः। विद्वत्तमाय चित्राय विश्वग्रासाय नन्दिने अधर्मशत्रुरूपाय दुन्दुभेर्मथनाय च अजातशत्रवे तुभ्यं जगत्प्राणाय ते नमः। नमो ब्रह्मशिरच्छेत्रे पञ्चवक्त्राय खड्गिने नमस्ते हरिकेशाय पञ्चवर्णाय वज्रिणे नमः पञ्चाक्षरायाध गोवर्धनधराय च प्रभवे सर्वलोकानां कालकूटविषादिने सिद्धेश्वराय सिद्धाय सहस्रवदनाय च नमः सहस्रहस्ताय सहस्रनयनाय च सहस्रमूर्तये तुभ्यं जिष्णवे जितशत्रवे काशीनाथाय गेह्याय नमस्ते विश्वसाक्षिणे हेतवे सर्वजीवानां पालकाय नमो नमः। जगत्संहारकायाथ त्रिधावस्थाय ते नमः। एकादशस्वरूपाय नमस्ते वह्निमूर्तये नरसिंहमहादर्पघातिने शरभाय च भस्माभ्यक्ताय तीर्थ्याय जाह्नवीजनकाय च देवदानवदैत्यानां गुरवे ते नमो नमः। दलिताञ्जनभासाय नमो वायुस्वरूपिणे स्वेच्छामन्द्रस्वरूपाय प्रसिद्धायात्मने नमः। वृषध्वजाय गोष्ठ्याय जगद्यन्द्रप्रवर्तिने अनाथाय प्रजेशाय विष्णुगर्वहराय च हरेर्विधातु कलहनाशनाय नमो नमः। नमस्ते दशहस्ताय गगनाय नमो नमः। कैवल्यफलदात्रे च परमाय नमो नमः। ज्ञानाय ज्ञानगम्याय खण्डारावप्रियाय च पद्मासनाय पुष्टाय निर्वाणाय नमो नमः। अयोनये सुदेहाय ह्युत्तमाय नमो नमः। अन्धकालाधिपतये विशालाक्षाय ते नमः। कुबेरबन्धवे तुभ्यं सोमाय सुखदायिने अमृतेश्वररूपाय कौबेराय नमो नमः। प्रियं वद समर्थाय धन्विने विभवे नमः। गिरिशाय गिरित्राय गिरिशान्दाय ते नमः। पारिजाताय बृहते पञ्चयज्ञाय ते नमः। तरुणाय विशिष्टाय बालरूपधराय च जीवितेशाय तुष्टाय पुष्टानां पतये नमः। भवहेत्यै हिरण्याय कनिष्ठाय नमो नमः। मध्यमाय विधात्रे ते शूराय सुभगाय च आदित्यतापनायाथ नमस्ते रुद्रमन्यवे। महाह्रदाय ह्रस्वाय वामनाय नमो नमः। नमस्तत्पुरुषायाथ चतुर्हस्ताय ते नमः। नमो धूर्जडये तुभ्यं जगदीशाय ते नमः। जगन्नाथस्वरूपाय लीलाविग्रहरूपिणे अनघाय नमस्तुभ्यम् अमराय नमो नमः। अमृताय नमस्तुभ्यम् अच्छात्राय नमो नमः। लोकाध्यक्षाय वै तुभ्यम् अनादिनिधनाय च। व्यक्तेतराय व्यक्ताय नमस्ते परमाणवे। लघुस्थूलस्वरूपाय नमः परशुधारिणे। नमः गड्वाङ्गहस्ताय नागहस्ताय ते नमः। वरदाभयहस्ताय खण्डाहस्ताय ते नमः। खस्मराय नमस्तुभ्यम् अजिताय नमो नमः। अणिमादिगुणेशाय पञ्चब्रह्ममयाय च पुरातनाय शुद्धाय बलप्रमथनाय च पुण्योदयाय पद्माय विरक्ताय नमो नमः। उदाराय विचित्राय विचित्रगतये नमः। वाग्विशुद्धाय चितये निर्गुणाय नमो नमः। परमेशाय शेषाय नमः पद्मधराय च महेन्द्राय सुशीलाय करवीरप्रियाय च महापराक्रमायाथ नमस्ते कालरूपिणे। विष्टरस्रवसे लोकचूढारत्नाय ते नमः। साम्राज्यकल्पवृक्षाय नमस्तुभ्यं तुषीमते। वरेण्याय नमस्तुभ्यं यज्ञरूपाय ते नमः। परमज्योतिषे पद्मगर्भाय सलिलाय च तत्त्वाधिकाय सर्वाय नमो दीर्घाय स्रग्विणे। नमस्ते पाण्डुरङ्गाय घोराय ब्रह्मरूपिणे। निष्कलाय नमस्तुभ्यं प्रपद्याय नमो नमः। नमो जयाय क्षेत्राय क्षेत्राणां पतये नमः। कलाधराय पूताय पञ्चभूतात्मने नमः। अनिर्विण्णाय तद्ध्याय पापनाशकराय च विश्वतच्चक्षुषे तुभ्यं मन्त्रिणे नन्दरूपिणे। सिद्धसाधकरूपाय मेदिनीरूपिणे नमः। अगण्याय प्रतापाय सुधाहस्ताय ते नमः। श्रीवल्लभाय चेघ्र्याय स्थाणवे मधुराय च। उपाधिरहितायाध नमः सुकृतराशये। नमो मुनीश्वरायाध शिवानन्दाय ते नमः। ऋभुघ्नाय नमस्तेजोराशयेऽनुत्तमाय च। चतुर्मूर्तिवपुस्थाय नमो बुद्धीन्द्रियात्मने। उपद्रवहरायाध प्रियसन्दर्शनाय च। भूतनाथाय मूलाय वीतरागाय ते नमः। नैष्कर्म्याय विरूपाय षट्चक्राय विशुद्धये। कुलेशायावनीभर्त्रे भुवनेशाय ते नमः। हिरण्यबाहवे जीववरदाय नमो नमः। आदिदेवाय भाग्याय चन्द्रसञ्जीवनाय च। हराय बहुरूपाय प्रसन्नाय नमो नमः। आनन्दपूरितायाथ कूटस्थाय नमो नमः। नमो मोक्षफलायाथ शाश्वताय विरागिणे। यज्ञभोक्त्रे सुषेणाय दक्षयज्ञविघातिने। नमः सर्वात्मने तुभ्यं विश्वपालाय ते नमः। विश्वगर्भाय गर्भाय देवगर्भाय ते नमः। संसारार्णवमग्नानां समुद्धरणहेतवे। मुनिप्रियाय खल्याय मूलप्रकृतये नमः। समस्तसिद्धये तेजोमूर्तये ते नमो नमः। आश्रमस्थापनायाथ वर्णिने सुन्दराय च। मृगबाणार्पणायाथ शारदावल्लभाय च। विचित्रमायिने तुभ्यम् अलङ्करिष्णवे नमः। बहिर्मुखमहादर्पमथनाय नमो नमः। नमोऽष्टमूर्तये तुभ्यं निष्कळङ्काय ते नमः। नमो हव्याय भोज्याय यज्ञनाथाय ते नमः। नमो मेध्याय मुख्याय विशिष्टाय नमो नमः। अम्बिकापतये तुभ्यं महादान्ताय ते नमः। सत्यप्रियाय सत्याय प्रियनृत्याय ते नमः। नित्यतृप्ताय वेदित्रे मृदुहस्ताय ते नमः। अर्धनारीश्वरायाथ कुठारायुधपाणये। वराहभेदिने तुभ्यं नमः कङ्काळधारिणे। महार्थाय सुसत्त्वाय कीर्तिस्तम्भाय ते नमः। नमः कृतागमायाथ वेदान्तपठिताय च। अश्रोत्राय श्रुतिमते बहुश्रुतितराय च। अघ्राणाय नमस्तुभ्यं गन्धावघ्राणकारिणे। पादहीनाय वोढ्रे च सर्वत्र गतये नमः। त्र्यक्षाय जननेत्राय नमस्तुभ्यं चिदात्मने। रसज्ञाय नमस्तुभ्यं रसनारहिताय च। अमूर्तायाथ मूर्ताय सदसस्पतये नमः। नमो जितेन्द्रियायाथ परं ज्योतिस्वरूपिणे। नमस्ते सर्वमर्त्यानामादिकर्त्रे भुवन्दये। सर्गस्थितिविनाशानां कर्त्रे ते प्रेरकाय च। नमोऽन्तर्यामिणे सर्वहृदिस्थाय नमो नमः। चक्रभ्रमणकर्त्रे ते पुराणाय नमो नमः। वामदक्षिणहस्तोत्थलोकेश हरिशालिने। नमः सकलकल्याणदायिने प्रसवाय च। स्वभावोदारधीराय सूत्रकाराय ते नमः। विषयार्णवमग्नानां समुद्धरणसेतवे अस्नेहस्नेहरूपाय वार्तादिक्रान्तवर्तिने। यत्र सर्वं यतः सर्वं सर्वं यत्र नमो नमः। नमो महार्णवायाध भास्कराय नमो नमः। भक्तिगम्याय भक्तानां सुलभाय नमो नमः। दुष्प्रदर्शाय दुष्टानां विजयाय विवेकिनाम् अतर्किताय लोकाय सुलोकाय नमो नमः। पूरयित्रे विशेषाय शुभाय च नमो नमः। नमः कर्पूरदेहाय सर्पहाराय ते नमः। नमः संसारपाराय कमनीयाय ते नमः। वह्निदर्पविघाताय वायुदर्पविघातिने जरातिकाय वीर्याय विश्वस्य व्यापिने नमः। सूर्यकोटिप्रकाशाय निष्क्रियाय नमो नमः। चन्द्रकोटिसुशीताय विमलाय नमो नमः। नमो गूढस्वरूपाय दिशां च पतये नमः। नमः सत्यप्रतिज्ञाय समस्ताय समाधये एकरूपाय शून्याय विश्वनाभिहृदाय च सर्वोत्तमाय कालाय प्राणिनां सुहृदे नमः। अन्नानां पतये तुभ्यं चिन्मात्राय नमो नमः। ध्येयाय ध्यानगम्याय ध्यानरूपाय ते नमः। नमस्ते शाश्वतैश्वर्यविभवाय नमो नमः। वरिष्ठायाथ गोप्त्रे च निधनायाग्रजाय च योगीश्वराय योगाय योगगम्याय ते नमः। नमः प्राणेश्वरायाथ सर्वशक्तिधराय च धर्माधाराय धन्याय पुष्कलाय नमो नमः। महेन्द्रोपेन्द्रचन्द्रार्कनमिताय नमो नमः। महर्षिवन्दितायाथ प्रकाशाय सुधर्मिणे नमो हिरण्यगर्भाय नमो हिरण्मयाय च जगद्बीजाय हरये सेव्याय क्रतवे नमः। आधिपत्याय कामाय यशसे ते प्रचेतसे नमो ब्रह्ममयायाध सकलाय नमो नमः। नमस्ते रुक्मवर्णाय नमस्ते ब्रह्मयोनये योगात्मने त्वभीताय दिव्यनृत्ताय ते नमः। जगदामेकबीजाय मायाबीजाय ते नमः। सर्वहृत्सन्निविष्टाय ब्रह्मचक्रभ्रमाय च ब्रह्मानन्दाय महते ब्रह्मण्याय नमो नमः। भूरिभारार्तिसंहर्त्रे विधिसारथये नमः। हिरण्यगर्भपुत्राणां प्राणसंरक्षणाय च दुर्वाससे षड्विकाररहिताय नमो नमः। नमो देहार्धकान्दाय षडूर्मिरहिताय च प्रकृत्यै भवनाशाय ताम्राय परमेष्ठिने अनन्तकोटिब्रह्माण्डनायकाय नमो नमः। एकाकिने निर्मलाय द्रविणाय दमाय च नमस्त्रिलोचनायाध शिपिविष्टाय बन्धवे त्रिविष्टपेश्वरायाध नमो व्याघ्रेश्वराय च विश्वेश्वराय दात्रे ते नमश्चन्द्रेश्वराय च व्याधेश्वरायायुधिने यज्ञकेशाय ते नमः। जैगीषव्येश्वरायाध दिवोदासेश्वराय च नागेश्वराय न्यायाय न्यायनिर्वाहकाय च शरण्याय सुपात्राय कालचक्रप्रवर्तिने विचक्षणाय दंष्ट्राय वेदाश्वाय नमो नमः। नीलजीमूतदेहाय परात्मज्योतिषे नमः। शरणागतपालाय महाबलपराय च सर्वपापहरायाध महानादाय ते नमः। कृष्णस्य जयदात्रे ते बिल्वकेशाय ते नमः। दिव्यभोगाय दूताय कोविदाय नमो नमः। कामपाशाय चित्राय चित्राङ्गाय नमो नमः। नमो मातामहायाध नमस्ते मातरिश्वने। निस्सङ्गाय सुनेत्राय विद्येशाय जयाय च व्याघ्रसम्मर्दनायाध मध्यस्थाय नमो नमः। अङ्गुष्ठशिरसालङ्कानाथदर्पहराय च वैयाघ्रपुरवासाय नमः सर्वेश्वराय च नमः परावरेशाय जगत्स्थावरमूर्तये नमोऽप्यनुपमेशाय शार्ङ्गिणे विष्णुमूर्तये। नारायणाय रामाय सुदीप्ताय नमो नमः। नमो ब्रह्माण्डमालाय गोधराय वरूधिने नमः सोमाय कूप्याय नमः पातालवासिने। नमस्ताराधिनाथाय वागीशाय नमो नमः। सदाचाराय गौराय स्वायुधाय नमो नमः। अदर्क्याय प्रमेयाय प्रमाणाय नमो नमः। कलिग्रासाय भक्तानां भुक्तिमुक्तिप्रदायिने संसारमोचनायाध वर्णिने लिङ्गरूपिणे सच्चिदानन्दरूपाय पापराशिहराय च गजारये विदेहाय त्रिलिङ्गरहिताय च अचिन्त्यशक्तये लङ्घ्यशासनायाच्युताय च नमो राजाधिराजाय चैतन्यविषयाय च नमः शुद्धात्मने ब्रह्मज्योतिषे स्वस्तिदाय च मयो भवे च दुर्ज्ञेय सामर्थ्याय च यज्वने चक्रेश्वराय वैतुभ्यं नमो नक्षत्रमालिने अनर्धनाशनायाध भस्मलेपकराय च सदानन्दाय विदुषे सगुणाय विरोधिने दुर्गमाय शुभाङ्गाय मृगव्याधाय ते नमः। प्रियाय धर्मधाम्ने ते प्रयोगाय विभागिने नाद्यायामृतपायाध सोमपाय तपस्विने नमो विचित्रवेषाय पुष्टिसंवर्धनाय च चिरन्दनाय धनुषे वृक्षाणां पतये नमः। निर्मायायाग्रगण्याय व्योमातीताय ते नमः। संवत्सराय लोप्याय स्थानदाय स्थविष्णवे व्यवसाय फलान्दाय महाकर्तृप्रियाय च गुणत्रयस्वरूपाय नमः सिद्धस्वरूपिणे नमः स्वरूपरूपाय स्वेच्छाय पुरुषाय च कालात्पराय वेद्याय नमो ब्रह्माण्डरूपिणे अनित्यनित्यरूपाय तदन्तर्वर्तिने नमः। नमस्तीर्थ्याय कूल्याय पूर्णाय वडवे नमः। पञ्चतन्मात्ररूपाय पञ्चकर्मेन्द्रियात्मने विशृङ्खलाय दर्पाय नमस्ते विषयात्मने। अनवद्याय शास्त्राय स्वतन्त्रायामृताय च नमः प्रौढाय प्राज्ञाय योगारूढाय ते नमः। मन्त्रज्ञाय प्रगल्भाय प्रदीपविमलाय च विश्ववासाय दक्षाय वेदनिःश्वसिताय च यज्ञाङ्गाय सुवीराय नागचूढाय ते नमः। व्याघ्राय बाणहस्ताय नमः स्कन्दाय साक्षिणे क्षेत्रज्ञाय रहस्याय स्वस्थानाय वरीयसे गहनाय विरामाय सिद्धान्ताय नमो नमः। महीधराय गृह्याय वडवृक्षाय ते नमः। ज्ञानदीपाय दुर्गाय सिद्धान्तैर्निश्चिताय च श्रीमते मुक्तिबीजाय कुशलाय विवासिने प्रेरकाय विशोकाय हविर्धानाय ते नमः। गम्भीराय सहायाय भोजनाय सुभोगिने महायज्ञाय तीक्ष्णाय नमस्ते भूतचारिणे। नमः प्रतिष्ठितायाथ महोत्साहाय ते नमः। परमार्थाय शिशवे प्रांशवे च कपालिने सहजाय गृहस्थाय सन्ध्यानाथाय विष्णवे सद्भिः सम्पूजितायाथ वितलासुरघातिने जनाधिपाय योग्याय कामेशाय किरीटिने अमोघविक्रमायाथ नग्नाय दलघातिने संग्रामाय नरेशाय नमस्ते शुचिभस्मने भूतिप्रियाय भूम्ने ते सेनाय चतुराय च मनुष्यबाह्यगतये कृतज्ञाय शिखण्डिने निर्लेपाय जडार्द्राय महाकालाय मेरवे नमो विरूपरूपाय शक्तिगम्याय ते नमः। नमः सर्वाय सदसत्सत्याय सुव्रताय च नमो भक्तिप्रियायाथ श्वेतरक्षापराय च सुकुमारमहापापहराय रथिने नमः। नमस्ते धर्मराजाय धनाध्यक्षाय सिद्धये महाभूताय कल्पाय कल्पनारहिताय च ख्याताय जितविश्वाय गोकर्णाय सुचारवे श्रोत्रियाय वदान्याय दुर्लभाय कुटुम्बिने विरजाय सुगन्धाय नमो विश्वम्भराय च भवातीताय तिष्याय नमस्ते सामगाय च चिन्मयाय नमः शुक्लज्योतिषे क्षेत्रगाय च अद्वैताय द्वितीयाय कल्पराजाय भोगिने सर्वभोगसमृद्धाय साम्परायाय ते नमः। नमस्ते स्वप्रकाशाय स्वच्छन्दाय सुतन्दवे सर्वज्ञमूर्तये तुभ्यं गुह्येशाय सुशान्तये शारदाय सुशीलाय कौशिकाय धनाय च अभिरामाय तत्त्वाय व्यालकल्पाय ते नमः। अरिष्टमथनायाथ सुप्रतीकाय ते नमः। आशवे ब्रह्मगर्भाय वरुणायाद्रये नमः। नमः कालाग्निरुद्राय श्यामाय सुजनाय च अहिर्बुध्न्याय जाराय दुष्टानां पतये नमः। नमः समयनाथाय समयाय गुहाय च दुर्लङ्घ्याय नमस्तुभ्यं छन्दसाराय दंष्ट्रिणे ज्योतिर्लिङ्गाय मित्राय जगतां हितकारिणे नमः कारुण्यनिधये श्लोकाय जयशालिने। ज्ञानोदयाय बीजाय जगद्विभ्रमहेतवे अवधूताय शिष्टाय छन्दसां पतये नमः। नमः फेन्याय गुह्याय सर्वबन्धविमोचिने उदारकीर्तये शश्वत् प्रसन्नवदनाय च वसवे वेदकाराय नमो भ्राजिष्णुजिष्णवे चक्रिणे देवदेवाय गदाहस्ताय पुत्रिणे पारिजातसुपुष्पाय गणाधिपतये नमः। सर्वशाखाधिपतये प्रजनेशाय ते नमः। सूक्ष्मप्रमाणभूताय सुरपार्श्वगताय च अशरीरशरीराय अप्रगल्भाय ते नमः। सुकेशाय सुपुष्पाय श्रुतये पुष्पमालिने मुनिध्येयाय मुनये बीजसंस्थमरीचये चामुण्डाजनकायाथ नमस्ते कृत्तिवाससे व्युप्तकेशाय योग्याय धर्मपीठाय ते नमः। महावीर्याय दीप्ताय बुद्धाय शनये नमः। विशिष्टेष्टाय सेनान्ये दिपते कारणाय च कारणानां भगवते बाणदर्पहराय च अतीन्द्रियाय रम्याय जनानन्दकराय च सदाशिवाय सौम्याय छिन्द्याय शशिमौलिने नमस्ते जादुकर्ण्याय सूर्याध्यक्षाय ते नमः। ज्योतिषे कुण्डलीशस्य वरदायाभयाय च वसन्ताय सुरभये जयारिमधनाय च प्रेम्णे पुरञ्जनायाध पृषदश्वाय ते नमः। रोजिष्णवे सुरजिते श्वेतपीताय ते नमः। नमस्ते चञ्चरीकाय तमिस्रमथनाय च प्रमाथिने निदाघाय चित्रगर्भाय ते नमः। शिवालयाय स्तुत्याय तीर्थदेवाय ते नमः। पत्तीनां पतये तुभ्यं विचित्रगतये नमः। नमो निस्तुलरूपाय सवित्रे तपसे नमः। अहङ्कारस्वरूपाय मेधाधिपतये नमः। अपाराय तत्त्वविदे क्षयद्वीराय ते नमः। पञ्चास्यायाग्रगण्याय विष्णुप्राणेश्वराय च अगोचराय याम्याय क्षेम्याय बडवाग्नये विक्रमाय स्वतन्त्राय स्वतन्त्रगतये नमः। वनानां पतये तुभ्यं नमस्ते जमदग्नये अनावृताय मुक्ताय मातृकापतये नमः। नमस्ते बीजकोशाय दिव्यानन्दाय ते नमः। नमस्ते विश्वदेवाय शान्तरागाय ते नमः। विलोचनसुदेवाय हेमगर्भाय ते नमः। अनाद्यन्ताय चण्डाय नमो नाथाय ते नमः। ज्ञानस्कन्दाय तुष्टाय कपिलाय महर्षये नमस्त्रिकाग्निकालाय देवसिंहाय ते नमः। नमस्ते मणिपूराय चतुर्वेदाय ते नमः। स्वरूपाणां स्वभावायान्तर्यागाय ते नमः। नमः श्लोक्याय वन्याय महाधर्माय ते नमः। प्रसन्नाय नमस्तुभ्यं सर्वात्मज्योतिषे नमः। स्वयंभुवे त्रिमूर्तीनामध्वातीताय ते नमः। ॐ स्वयंभुवे त्रिमूर्तीनामध्वातीताय ते नमः। वन्दे शम्भुमुमापतिं। उमापतिं सुरगुरुं वन्दे जगत्कारणम्। वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिम्। वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियम्। वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्।